ओम वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानंदं कृष्णं वंदे जगद्गुरुम्। आज 16 अप्रैल और 16वें अध्याय का 22वां श्लोक। एतैर्विमुक्तः कौन्तेय तमोद्वारे स्थिरभिर्नरः आचरत्यात्मनः श्रेयस्ततो याति परां गतिम्। एतैर्विमुक्तः कौन्तेय तमोद्वारे स्थिरभिर्नरः आचरत्यात्मनः श्रेयस्ततो याति परां गतिम्। ओम वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानंदं कृष्णं वंदे जगद्गुरुम्। एतैर्विमुक्तः कौन्तेय तमोद्वारे स्थिरभिर्नरः आचरत्यात्मनः श्रेयस्ततो याति परां गतिम्। एतैर्विमुक्तः कौन्तेय तमोद्वारे स्थिरभिर्नरः आचरत्यात्मनः श्रेयस्ततो याति परां गतिम्। एवं सतति युक्ता ये भक्तास्त्वं पर्युपास्ते ये चाप्यक्षरं व्यक्तं तेषां के योगवित्तमः। एतैर्विमुक्तः कौन्तेय तमोद्वारे स्थिरभिर्नरः आचरत्यात्मनः श्रेयस्ततो याति परां गतिम्। एतैर्विमुक्तः कौन्तेय तमोद्वारे स्थिरभिर्नरः आचरत्यात्मनः श्रेयस्ततो याति परां गतिम्। एतैर्विमुक्तः कौन्तेय तमोद्वारे स्थिरभिर्नरः आचरत्यात्मनः श्रेयस्ततो याति परां गतिम्। श्री भगवान उवाच एतैर्विमुक्तः कौन्तेय तमोद्वारे स्थिरभिर्नरः आचरत्यात्मनः श्रेयस्ततो याति परां गतिम्। एतैर्विमुक्तः कौन्तेय तमोद्वारे स्थिरभिर्नरः आचरत्यात्मनः श्रेयस्ततो याति परां गतिम्। मय्यावेशमनो ये मां नित्ययुक्ता उपास्ते श्रद्धया पर्युपेतास्ते मे युक्तः तमामते। एतैर्विमुक्तः कौन्तेय तमोद्वारे स्थिरभिर्नरः आचरत्यात्मनः श्रेयस्ततो याति परां गतिम्। एतैर्विमुक्तः कौन्तेय तमोद्वारे स्थिरभिर्नरः आचरत्यात्मनः श्रेयस्ततो याति परां गतिम्। ये त्वक्षरमनिर्देशमव्यक्तं पर्युपास्ते सर्वत्रैकं चिन्त्यं च कूटस्थं चलं ध्रुवम्। एतैर्विमुक्तः कौन्तेय तमोद्वारे स्थिरभिर्नरः आचरत्यात्मनः श्रेयस्ततो याति परां गतिम्। एतैर्विमुक्तः कौन्तेय तमोद्वारे स्थिरभिर्नरः आचरत्यात्मनः श्रेयस्ततो याति परां गतिम्। संयमेन्द्रियग्रामं सर्वत्र सम्बुद्धया ते प्राप्नुवन्ति मामेव सर्वभूतिते रतः। एतैर्विमुक्तः कौन्तेय तमोद्वारे स्थिरभिर्नरः आचरत्यात्मनः श्रेयस्ततो याति परां गतिम्। एतैर्विमुक्तः कौन्तेय तमोद्वारे स्थिरभिर्नरः आचरत्यात्मनः श्रेयस्ततो याति परां गतिम्। क्लेशोदिक्तरस्तेषाम् अव्यक्तासक्तेषाम् अव्यक्ता हि गतिर्दुःखं देहवद्भिर्वाप्यते। एतैर्विमुक्तः कौन्तेय तमोद्वारे स्थिरभिर्नरः आचरत्यात्मनः श्रेयस्ततो याति परां गतिम्। एतैर्विमुक्तः कौन्तेय तमोद्वारे स्थिरभिर्नरः आचरत्यात्मनः श्रेयस्ततो याति परां गतिम्। ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्परा अनन्येन योगेन मां ध्यायन्ति उपास्ते। एतैर्विमुक्तः कौन्तेय तमोद्वारे स्थिरभिर्नरः आचरत्यात्मनः श्रेयस्ततो याति परां गतिम्। एतैर्विमुक्तः कौन्तेय तमोद्वारे स्थिरभिर्नरः आचरत्यात्मनः श्रेयस्ततो याति परां गतिम्। तेषामहं समुद्धर्ता मृत्संसारसागरात् भवामि न चिरात् पार्थ मय्यावेशितचेतसाम्। एतैर्विमुक्तः कौन्तेय तमोद्वारे स्थिरभिर्नरः आचरत्यात्मनः श्रेयस्ततो याति परां गतिम्। एतैर्विमुक्तः कौन्तेय तमोद्वारे स्थिरभिर्नरः आचरत्यात्मनः श्रेयस्ततो याति परां गतिम्। मय्येव मनः धत्स्व मयि बुद्धिं निवेशय निवसिष्यसि मय्येव अतूर्ध्वं न संशयः। आचरत्यात्मनः श्रेयस्ततो याति परां गतिम्। एतैर्विमुक्तः कौन्तेय तमोद्वारे स्थिरभिर्नरः आचरत्यात्मनः श्रेयस्ततो याति परां गतिम्। एतैर्विमुक्तः कौन्तेय तमोद्वारे स्थिरभिर्नरः आचरत्यात्मनः श्रेयस्ततो याति परां गतिम्। अच्चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामेच्छाप्तुं धनञ्जय। एतैर्विमुक्तः कौन्तेय तमोद्वारे स्थिरभिर्नरः आचरत्यात्मनः श्रेयस्ततो याति परां गतिम्। एतैर्विमुक्तः कौन्तेय तमोद्वारे स्थिरभिर्नरः आचरत्यात्मनः श्रेयस्ततो याति परां गतिम्। अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव
मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि। एतैर्विमुक्तः कौन्तेय तमोद्वारे स्थिरभिर्नरः आचरत्यात्मनः श्रेयस्ततो याति परं गतिम्। एतैर्विमुक्तः कौन्तेय तमोद्वारे स्थिरभिर्नरः आचरत्यात्मनः श्रेयस्ततो याति परं गतिम्। अथैतदप्रसक्तोऽसि कर्तुम् उद्योगमाश्रितः सर्वे कर्मफलत्यागं ततः कुरु यतात्मान्। एतैर्विमुक्तः कौन्तेय तमोद्वारे स्थिरभिर्नरः आचरत्यात्मनः श्रेयस्ततो याति परं गतिम्। एतैर्विमुक्तः कौन्तेय तमोद्वारे स्थिरभिर्नरः आचरत्यात्मनः श्रेयस्ततो याति परं गतिम्। श्रेयो हि ज्ञानमभ्यासात् ज्ञानाध्यानं विशिष्यते ध्यानात् कर्मफलत्यागस्त्यागात् शान्तिरनन्तरम्। एतैर्विमुक्तः कौन्तेय तमोद्वारे स्थिरभिर्नरः आचरत्यात्मनः श्रेयस्ततो याति परं गतिम्। एतैर्विमुक्तः कौन्तेय तमोद्वारे स्थिरभिर्नरः आचरत्यात्मनः श्रेयस्ततो याति परं गतिम्। अद्वेष्टा सर्वभूतानां मैत्रः करुणा एव च निर्ममो निरहङ्कारः समदुःखः सुखः च मे। एतैर्विमुक्तः कौन्तेय तमोद्वारे स्थिरभिर्नरः आचरत्यात्मनः श्रेयस्ततो याति परं गतिम्। एतैर्विमुक्तः कौन्तेय तमोद्वारे स्थिरभिर्नरः आचरत्यात्मनः श्रेयस्ततो याति परं गतिम्। सन्तुष्टः सत्तं योगी यतात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिर्यो मद्भक्तः स मे प्रियः। एतैर्विमुक्तः कौन्तेय तमोद्वारे स्थिरभिर्नरः आचरत्यात्मनः श्रेयस्ततो याति परं गतिम्। एतैर्विमुक्तः कौन्तेय तमोद्वारे स्थिरभिर्नरः आचरत्यात्मनः श्रेयस्ततो याति परं गतिम्। यस्मान्नो द्विजते लोको लोकान्नो द्विजते च हर्षामर्षभयोद्वेगैर्मुक्तो यः स च मे प्रियः। एतैर्विमुक्तः कौन्तेय तमोद्वारे स्थिरभिर्नरः आचरत्यात्मनः श्रेयस्ततो याति परं गतिम्। एतैर्विमुक्तः कौन्तेय तमोद्वारे स्थिरभिर्नरः आचरत्यात्मनः श्रेयस्ततो याति परं गतिम्। अनपेक्षः शुचिर्दक्षः उदासीनो गतव्यथा सर्वारम्भपरित्यागी यो मद्भक्तः स मे प्रियः। एतैर्विमुक्तः कौन्तेय तमोद्वारे स्थिरभिर्नरः आचरत्यात्मनः श्रेयस्ततो याति परं गतिम्। एतैर्विमुक्तः कौन्तेय तमोद्वारे स्थिरभिर्नरः आचरत्यात्मनः श्रेयस्ततो याति परं गतिम्। यो न हृष्यति न द्वेष्टि न शोचति न काञ्चति शुभाशुभपरित्यागी भक्तिमान्यः स मे प्रियः। एतैर्विमुक्तः कौन्तेय तमोद्वारे स्थिरभिर्नरः आचरत्यात्मनः श्रेयस्ततो याति परं गतिम्। एतैर्विमुक्तः कौन्तेय तमोद्वारे स्थिरभिर्नरः आचरत्यात्मनः श्रेयस्ततो याति परं गतिम्। समाशत्रौ च मित्रे च तथा मानापमानयोः शीतोष्ण सुखदुःखेषु समासङ्गविवर्जितः। एतैर्विमुक्तः कौन्तेय तमोद्वारे स्थिरभिर्नरः आचरत्यात्मनः श्रेयस्ततो याति परं गतिम्। एतैर्विमुक्तः कौन्तेय तमोद्वारे स्थिरभिर्नरः आचरत्यात्मनः श्रेयस्ततो याति परं गतिम्। तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेता स्थिरमतिः भक्तिमान् मे प्रियो नरः। एतैर्विमुक्तः कौन्तेय तमोद्वारे स्थिरभिर्नरः आचरत्यात्मनः श्रेयस्ततो याति परं गतिम्। एतैर्विमुक्तः कौन्तेय तमोद्वारे स्थिरभिर्नरः आचरत्यात्मनः श्रेयस्ततो याति परं गतिम्। ये तु धर्म्यामृतमिदं यथोक्तं पर्युपास्ते श्रद्धाना मत्परमा भक्तास्तेति मे प्रियः। एतैर्विमुक्तः कौन्तेय तमोद्वारे स्थिरभिर्नरः आचरत्यात्मनः श्रेयस्ततो याति परं गतिम्। एतैर्विमुक्तः कौन्तेय तमोद्वारे स्थिरभिर्नरः आचरत्यात्मनः श्रेयस्ततो याति परं गतिम्। ओम तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे भक्ति योगो नाम 12वाध्याय। हरि ओम तत्सत् हरि ओम तत्सत् हरि ओम तत्सत्। श्रीकृष्णार्पणमस्तु। सोम भूयात्। एतैर्विमुक्तः कौन्तेय तमोद्वारे स्थिरभिर्नरः आचरत्यात्मनः श्रेयस्ततो याति परं गतिम्। एतैर्विमुक्तः कौन्तेय तमोद्वारे स्थिरभिर्नरः आचरत्यात्मनः श्रेयस्ततो याति परं गतिम्। ओम वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। एतैर्विमुक्तः कौन्तेय तमोद्वारे स्थिरभिर्नरः आचरत्यात्मनः श्रेयस्ततो याति परं गतिम्। एतैर्विमुक्तः कौन्तेय तमोद्वारे स्थिरभिर्नरः आचरत्यात्मनः श्रेयस्ततो याति परं गतिम्। ओम अर्थ।
हे अर्जुन, इन तीनों नरक के द्वारों से मुक्त पुरुष अपने कल्याण का आचरण करता है, इससे वह परम गति को जाता है, अर्थात मुझको प्राप्त हो जाता है। ओम शांति शांति शांति।